योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। नमो नमः। आचार्य प्रथम वर्षस्य तृतीयायां कक्षायां वैयाकरणभूषणसारस्य मंगलाचरणमादाय पुनः एकवारं भवतां समेषां समक्षम् अहं समुपस्थितः। इतः पूर्वं पूर्वकक्षायां श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते इति कारिकया सप्तब्रह्मणः जगत् विवर्तरूपं वर्तते इति भवन्तः अधीतवन्तः। ततः परम् अशेषफलदातारं भवाब्धितरणेतरिं शेषाशेषार्थलाभार्थं प्रार्थये शेषभूषणम् इति अनेन श्लोकेन भवन्तः मोक्षरूपं प्रयोजनम् अस्य शास्त्रस्य वर्तते इति भवन्तः अधीतवन्तः। अशेष फलदातारम अशेष फलस्य दाता तरी अशेष फल मध्ये संपूर्ण फल मध्ये मोक्ष रूपं फलमपि वर्तते। अस्मात् कारणात् मोक्ष रूप फलस्यापि यह दाता तम दातारं शेषभूषणं शिवं विष्णुं वा प्रार्थये। अशेष फल प्राप्तुं प्रार्थये। तर्हि यानि सर्वाणि फलानि सन्ति मानव जीवनस्य तानि सर्वाणि फलानि प्राप्तुं शक्यते इति भावः। अतः मोक्षरूपं प्रयोजनं द्वितीयायां कक्षायां द्वितीये मंगले श्लोके भवन्तः अधीतवन्तः। इदानीं स्वकीय परंपरायां ये प्रामाणिकाः आचार्याः वर्तन्ते पाणिन्यादयः त्रयः मुनयः तान् अथ च स्वपितरं स्वानुकूलयितुं प्रणति कौण्डभट्टः। उक्तं हि मातृदेवो भव पितृदेवो भव आचार्यदेवो भव इति श्रुतिः अपि वदति। तया श्रुत्या इदानीम् आचार्यान् प्रमाणभूतान् आचार्यान् अथ च स्वपितरं प्रणमति कौण्डभट्टः। तद्धि तृतीयं मंगलाचरणं वर्तते कौण्डभट्टस्य। पाणिन्यादिमुनीन् प्रणम्य पितरं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणादिफलिकां पुंभाववाग्देवतां ढुण्डिं गौतमजैमनीयवचन व्याख्यातृभिर्दूषितान्
सिद्धांतानुपपत्तिभिः प्रकटये तेषां वचो दूषये इति। तृतीयं मंगलमस्ति वैयाकरणभूषणसारस्य। पाणिन्यादिमुनीन् प्रणम्य, प्रणम्य इति क्रियापदमस्ति। पाणिन्यादिमुनीन् प्रणम्य, पाणिन्यादिमुनीन् इत्यस्य पाणिन्यादिमुनीन् प्रणम्य इत्यस्य अर्थः पाणिनिं प्रणम्य, कात्यायनं प्रणम्य, अथ च पतंजलिं प्रणम्य इत्यर्थः वर्तते। कथम? यतो हि पाणिन्यादिमुनीन् इत्यस्य विग्रहः वर्तते, विच्छेदः वर्तते, विग्रहः अस्ति। पाणिनिः आदिः येषां ते पाणिन्यादयः, पाणिन्यादयश्च ते मुनयः इति पाणिन्यादिमुनयः, तान् पाणिन्यादिमुनीन्। तो पाणिन्यादयः इत्यत्र बहुव्रीहि समासः, पुनश्च पाणिन्यादिमुनीन् इत्यत्र कर्मधारय समासः। तो पाणिन्यादिमुनीन्, अत्र पाणिन्यादि इति आदिपदेन कात्यायनस्य पतंजलेश्च ग्रहणं वर्तते। अतएव अर्थो भवति पाणिन्यादिमुनीन् इत्यस्य यत् पाणिनिं प्रणम्य, कात्यायनं प्रणम्य, महाभाष्यकारं प्रणम्य, पितरं प्रणम्य, स्वपितरं प्रणम्य। कौण्डभट्टस्य पितुः नाम रङ्गोजीभट्टः वर्तते। रङ्गोजीभट्टः भट्टोजीदीक्षितस्य भ्राता। कौण्डभट्टस्य अथ च पिता रङ्गोजीभट्टः। स्वपितरं प्रणम्य, पिता कीदृशः अस्ति तर्हि पितरम् इत्यस्य विशेषणं दीयते रङ्गोजीभट्टाभिधम् अभिदधाति अनेन इति अभिधा। अभिधा इत्यस्य नाम इत्यर्थः। आतश्चोपसर्गे इत्यनेन अंग प्रत्ययः। तो अंग प्रत्ययान्तः करणे अंग प्रत्ययः अभिधा इत्यत्र। तर्हि रङ्गोजीभट्टः अभिधा अर्थात नाम यस्य तम रङ्गोजीभट्टाभिधं पितरं प्रणम्य, रङ्गोजीभट्टनामकं स्वपितरं प्रणम्य। अथ च रङ्गोजीभट्टाभिधः पिता कीदृशः अस्ति? पुनश्च अपरं विशेषणं ददाति कौण्डभट्टः यत् अस्माकं पितरः कीदृशाः सन्ति? अस्माकं पिता कथम् अस्ति? तर्हि द्वैतध्वान्तनिवारणादिफलिकां पुंभाववाग्देवतां। तो द्वैतध्वान्तनिवारणादिफलिकाम् इत्यस्य अर्थः द्वैत रूपं जद ध्वान्तं तमः अंधकारः, द्वैतध्वान्तं, द्वैतरूपं जद ध्वान्तं तमः अंधकारः, द्वैतध्वान्त निवारणादि फलं जस्याः ताम द्वैतध्वान्त निवारणादि फलिकाम पुंभाव वाग्देवताम। तो द्वैत शब्दस्य कः अर्थः? द्वैत शब्दस्य व्युत्पत्तिस्तावत् द्वाभ्यां जडत्वा जडत्व विरुद्ध धर्माभ्याम इतः ज्ञातः यस् चैतन्य रूपः
तत्र भवं द्वैतम। द्वैतम इत्यस्य अर्थः अज्ञानम, भाव रूपम अज्ञानम द्वैतम, मिथ्या ज्ञानम। और मिथ्या ज्ञानम एवं द्वैतम इत्यस्य अर्थः मिथ्या ज्ञानम, जडत्वाजडत्वाभ्याम, जडत्वाजडत्व विरुद्ध धर्माभ्याम इतः ज्ञातः यश्चैतन्य रूपः और तत्र इति द्वितः और तत्र भवं द्वैतम। द्वैतम अर्थात मिथ्या ज्ञानम अज्ञानम, भाव रूपम ज्ञानम मिथ्या ज्ञानम वा। और तदेव ध्वांतम, द्वैतम च तद्ध्वांतम इति द्वैतध्वांतम इत्यत्र कर्मधारय समासः। द्वैतध्वांतम इत्यत्र द्वैतध्वांतम इत्यत्र कर्मधारय समासः। अद्वैतध्वांतम निवारणादि फलम जस्यास्ताम द्वैतध्वांत निवारणादि फलिकाम पुंभाव वाग देवता विशेषणमस्ति। अब अथ पुंभाव वाग देवता इति पितरम इत्यस्य विशेषणमस्ति। तर्हि पुनश्च अथवा इन धातो भावे अक्त प्रत्यय। तर्हि इन ई धातो भावे अक्त प्रत्यय कृते सति इतम अर्थात ज्ञानम, भावे अक्त प्रत्यय इन धातो भावे अक्त प्रत्यय कृते सति इतम रूपम भवति। इतम इत्यस्य अर्थः ज्ञानम। द्वयोः विरुद्ध धर्मयोः इतम इति द्वितम, द्वितम इतम ज्ञानम। इन धातु अक्त प्रत्यय कृते सति इतम ज्ञानम और द्वयोः विरुद्ध धर्मयोः इतम ज्ञानम इति द्वितम। और द्वितम एव इति द्वैतम। अद्वैतध्वान तदेव ध्वांतम इति द्वैतध्वांतम। अद्वैतध्वांतम निवारणादि फलम जस्यास्ताम द्वैतध्वांत निवारणादि फलिकाम इत्यपि विग्रह। अथवा द्वयोः भावः इति द्वितः तत्र भवं द्वैतम इत्यपि विग्रह कृतः अस्ति शास्त्रे। अद्वैतं च तद्ध्वान्तम इति द्वैतध्वान्तम। अद्वैतध्वान्तम द्वैतध्वान्तम निवारणादि फलम जस्यास्तां द्वैतध्वांत निवारणादि फलिकाम। आदिना द्वैतध्वांत निवारणादि इत्यत्र आदिपदेन कस्य ग्रहणं? तत् मोक्षस्य और सद्ज्ञानस्य संग्रहः वर्तते। मोक्षस्य आदिपदेन मोक्षस्य ग्रहणं और सद्ज्ञानस्य च ग्रहणं। तर्हि कोऽर्थः आगच्छति? अर्थात् अस्माकं पिता एतादृशः वर्तते यत् अज्ञान रूपं यत् अंधकारम् अस्ति तस्य अंधकारस्य निवारणम् एव फलम् अस्माकं पितुः वर्तते। अर्थात् अस्माकं पिता स्ववेदांत ज्ञानेन द्वैत रूपं यत् तमः वर्तते, रूपं यत् तमः वर्तते तस्य निवारणं करोति। तस्य निवारणम् अस्माकं पितुः फलमस्ति, फलरूपमस्ति। अस्माकं पित्रा निवारणं क्रियते द्वैत रूप ज्ञानस्य, अर्थात् अद्वैत ज्ञानस्य प्रतिपादनं क्रियते। अद्वैत ज्ञानं व्यवस्थाप्यते अस्माकं पित्रा। एतादृशः अस्माकं पिता वर्तते। अथ च पुंभाव वाग्देवतां, वाचां देवता इति वाग्देवता
ताम वाग्देवताम। अब पुंसा भाव पुंसा पुंसा भाव इति पुंभाव, पुंसा भाव अर्थात पुंसा भाव इति पुंभाव। पुंभाव रूपा वाग्देवता इति पुंभाव वाग्देवता ताम पुंभाव वाग्देवताम। बहु अत्र एवं कर्तव्यम। पुंभावः पुंसा भावः वाग्देवता जस्यास्ताम पुंभाव वाग्देवताम। अर्थात अस्माकं पिता एतादृशः वर्तते यत् साक्षात् वाग्देवी सरस्वती पुमान रूपेण पुंभाव रूपेण साक्षात् वाग्देवी सरस्वती पुंभाव रूपेण अवतीर्णा वर्तते इति भावः वर्तते। अर्थात अस्माकं पिता भगवत्याः सरस्वत्याः पुंभाव रूपः अस्माकं पिता अस्ति इति तात्पर्यं वर्तते। तर्हि द्वैतध्वान्त निवारणादि फलिकां पुंभाव वाग्देवतां रंगोजी भट्टाभिधं स्वपितरं प्रणम्य। पाणिन्यादि मुनीन् प्रणम्य अच्च द्वैतध्वान्त निवारणादि फलिकां पुंभाव वाग्देवतां रंगोजी भट्टाभिधं रंगोजी भट्ट नामकं पितरं स्वपितरं प्रणम्य। अथ च धुंडिं प्रणम्य। धुंडी शब्दस्य अर्थः गणेशः। धुंडिं गणेशं प्रणम्य। धुंढति अन्विष्यति धुंढति अन्विष्यति प्रतिबंधकान् विनाशितुं। धुंडिम् इत्यस्य विग्रह वर्तते यत् धुंढति अर्थात अन्विष्यति। कान् अन्विष्यति? प्रतिबंधकान् विघ्नान्। कथं विघ्नान् अन्विष्यति? विनाशितुं नाशितुं विनाशं कर्तुं विघ्नान् अन्विष्यति यः सः धुंडिः। तादृशं धुंडिं गणेशं प्रणम्य। धुंडिमित्यस्य एतादृशः विग्रहः। धुंडिमित्यस्य विग्रहः पुनः एकवारं वदामि। धुंढति अन्विष्यति प्रतिबंधकान् अर्थात विघ्नान् विनाशितुम् इति धुंडिः। धुंडिः गणेशः। तं धुंडिं गणेशं प्रणम्य। तर्हि पाणिन्यादि मुनीन् प्रणम्य धुंडिं प्रणम्य द्वैतध्वान्त निवारणादि फलिकां पुंभाव वाग्देवतां रंगोजी भट्टाभिधं स्वपितरं प्रणम्य। गौतम जैमिनीय वचन व्याख्यातृभिर्दूषितान्। गौतम जैमिनीय वचन व्याख्यातृभिः इत्यस्य अर्थः वर्तते यत् गौतम संबंधी यद वचनम जैमिनी संबंधी यद वचनम तेषां तद्वचनस्य ये व्याख्यातारः सन्ति तै व्याख्यातृभिर् ये सिद्धान्ता दूषिताः सन्ति तान् सिद्धान्तान् प्रकटये। दूषितान् सिद्धान्तान् उद्धर्तुम्। अर्थात गौतमेन साकं न अस्माकं विरोधः, जैमिनिना साकं न अस्माकं विरोधः। अस्माकं अस्माभिः सह अस्माकं कैसः विरोधः? अस्माकं विरोधः ये व्याख्यातारः सन्ति
जैमिनीय वचनस्य जे व्याख्यातारः सन्ति, गौतम वचनस्य जे व्याख्यातारः सन्ति, तैः साकम् अस्माकं विरोधः वर्तते। न तु तैः ऋषिभिः सह अस्माकं विरोधः। ते ऋषयः अपि तथैव स्वीकुर्वन्ति यथा वयं स्वीकुर्मः इति इत्यपि भावः अत्र वदति कौण्डभट्टः। तर्हि अस्य विग्रहः कः? तर्हि गौतमजैमिनीयवचनं, गौतमश्च जैमिनीश्च इति गौतमजैमिनी तत्र भवम् इति विग्रहे कृते सति, या तत्र तस्य इदं इति विग्रहे कृते सति वृद्धाच्छ इति सूत्रेण छ प्रत्ययो भवति। तर्हि गौतम जैमिनी इत्यत्र द्वन्द्वः, और तत्र तस्य इदम् इति विग्रहे, तस्य इदम् इति विग्रहे कृते सति वृद्धाच्छ इत्यनेन छ प्रत्यये गौतम जैमिनीय इति भवति। और गौतम जैमिनी अर्थात गौतम संबंधी, जैमिनी संबंधी इत्यर्थो भवति। तो गौतम संबंधी जैमिनी संबंधी यद् वचनं, तो गौतम संबंधी वचनं किमस्ति? गौतम संबंधी, गौतमेन न्यायसूत्राणि रचितानि सन्ति। तर्हि न्यायसूत्रस्य प्रणेता गौतमः। तत् न्यायवचनं, गौतमस्य वचनं, गौतम संबंधी वचनं न्यायसूत्रं। जैमिनिना मीमांसा सूत्राणि रचितानि। तर्हि जैमिनी संबंधी वचनं मीमांसा सूत्राणि। तर्हि गौतम सूत्राणां जे व्याख्यातारः सन्ति, प्राचीनाः नैयायिकाः, नव्याश्च नैयायिकाः, यावन्तः नैयायिकाः जे व्याख्यातारः नैयायिकाः। तथा च जैमिनिना मीमांसा सूत्राणि रचितानि। तर्हि मीमांसा सूत्राणां, न्यायसूत्राणां जे व्याख्यातारः सन्ति, अथ च मीमांसा सूत्राणां जे व्याख्यातारः सन्ति, तैः व्याख्यातृभिः, तर्हि गौतम जैमिनीय वचन व्याख्यातृभिः अर्थात गौतम वचनस्य जैमिनी वचनस्य न्यायसूत्राणां जे व्याख्यातारः, अथ च मीमांसा सूत्राणां जे व्याख्यातारः सन्ति, तैः व्याख्यातृभिः दूषितान् सिद्धान्तान्, गौतम जैमिनीय वचन व्याख्यातृभिर्दूषितान् सिद्धान्तान् प्रकटये, स्वसिद्धान्तान् प्रकटये। अस्माकं सिद्धान्ताः न्यायसूत्राणां जे व्याख्यातारः सन्ति, अथ च मीमांसासूत्राणां जे व्याख्यातारः सन्ति, तैः व्याख्यातृभिः दूषिताः अस्माकं जे सिद्धान्ताः सन्ति, तान् सिद्धान्तान् प्रकटये। अथ च तेषां वचो दूषये, और तेषां यद् वचः व्याख्यातॄणां यद् वचः वर्तते, और तेषां वचः दूषये। तेषां वचनस्यापि तेषां वचनस्यापि निराकरणम् अहं करिष्यामि इति भावः वर्तते। तर्हि उपपत्तिभिः कथं तेषां वचनानां निराकरणं, व्याख्यात्री ये व्याख्यातारः सन्ति, तेषां वचनानां निराकरणं कथं करिष्यामि, और स्वसिद्धान्तानां प्रकाशनं कथं करिष्यामि, तदानीम् उच्यते उपपत्तिभिः। उपपत्तिः का नाम उपपत्तिः? अंकद्वयस्य प्रश्न आगच्छति, का नाम उपपत्तिः? तर्हि साधक बाधक युक्ति उपपत्तिः उच्यते। साधिकाया युक्तिः अथ च बाधिका युक्तिः, अर्थात स्वसिद्धान्तस्य साधिकाया युक्तिः वर्तते, तया युक्त्या अथ च तेषां
ये व्याख्यातारः सन्ति तेषां वचने बाधिका या युक्ति वर्तते तई युक्ति भी उपपत्ति भी अर्थात उभयत्रन्वय कर्तव्य तेषां वचो दूषये अर्थात बाधक युक्ति भी तेषां वचनस्य दूषणं करिष्यामि अथ साधक युक्ति भी स्व सिद्धान्तस्य प्रकाशनं करिष्यामि इति वदति कौण्डभट्टः अत्र यत् स्व गौतमजैमिनीय वचन व्याख्यात्विर्दूषितान् सिद्धान्तान् प्रकटये अतेषां वचो दूषये उपपत्तिः अर्थात साधक बाधक युक्तिभिः स्वसिद्धान्तस्य प्रकाशं करिष्यामि अथ च ये बाधक युक्तिभिः तेषां वचनस्य निराकरणं करिष्यामि इति भावः वर्तते। मन्ये स्पष्टमस्ति यत् इदानीं पुनः आहत्य वदामि यत् पाणिनिं प्रणम्य पाणिन्यादिमुनिं प्रणम्य अर्थात पाणिनिं प्रणम्य कात्यायनं प्रणम्य भाष्यकारं पतंजलिं प्रणम्य द्वैतध्वान्त निवारणादि फलिकां पुंभाव वाग्देवतां रंगोजिभट्टाभिधं रंगोजिभट्टनामकं स्वपितरं प्रणम्य ढुंढिं प्रणम्य गणेशं प्रणम्य गौतम जैमिनीय वचन व्याख्यात्रिभिर्दूषितान् गौतम सूत्राणां जैमिनीय सूत्राणां ये व्याख्यातारः सन्ति तै व्याख्यात्रिभिः ये अस्माकं सिद्धान्ताः दूषिताः सन्ति तान् सिद्धान्तान् साधक युक्तिभिः प्रकटये अथ च ये व्याख्यातारः सन्ति तेषां वचनस्य बाधक युक्तिभिः निराकरणं करिष्यामि अहं कौण्डभट्टः इति श्लोकस्य हार्दः भावः। इदानीं यावत् त्रीणि मङ्गलानि कृतानि कौण्डभट्टेन वैयाकरणभूषणसारस्य त्रीणि मङ्गलानि सन्ति एतत् त्रयं मङ्गलम्। इदानीं वैयाकरण मतोन्मज्जिनी ग्रन्थः वर्तते भट्टोजीदीक्षितस्य तत्र यत् मङ्गलाचरणमस्ति तत् मङ्गलाचरणं करोति कौण्डभट्टः। तत्र वैयाकरण मतोन्मज्जिनी टीका वर्तते जा ग्रन्थः वर्तते तस्मिन् ग्रन्थे यावन्तः श्लोकाः सन्ति एते अत्र यावन्तः श्लोकाः वैयाकरणभूषणसारे समागताः वैयाकरण मतोन्मज्जिनी ग्रन्थस्य श्लोकाः वर्तन्ते और ते श्लोकाः भट्टोजीदीक्षित विरचिताः सन्ति तत् तेषां श्लोकानां व्याख्यानमत्र कृतमस्ति कौण्डभट्टेन वैयाकरणभूषणसारे अस्मिन् ग्रन्थे व्याख्यानं कृतमस्ति। तर्हि इदानीं वैयाकरण मतोन्मज्जिनी ग्रन्थे यत् मङ्गलाचरणं भट्टोजीदीक्षितेन कृतं तत् मङ्गलं व्याख्यातुं लिखति कौण्डभट्टः। तत्र लिखति अवतरणरूपेण कि कथं भट्टोजीदीक्षितः मङ्गलं करोति तर्हि प्रारब्धुम् इष्टं प्रारब्धितस्य यत् प्रतिबन्धकस्य अर्थः विघ्न प्रारब्धित प्रतिबन्धकोपशमनाय प्रारम्भ इष्टस्य प्रारम्भ इष्टे यानि प्रतिबन्धिकानि सन्ति ये विघ्नाः सन्ति तान् उपशमनाय नाशयितुं कृतं फणिस्मरणं रूपं मङ्गलं फणिभाषित भाष्याब्दे तो फणिस्मरण रूपं मङ्गलं भट्टोजीदीक्षितः फणिस्मरण रूपं मङ्गलं करोति तस्मिन् ग्रन्थे अर्थात फणि इत्यनेन पतंजलि
गृह्यते। अस्माकं प्रामाणिकः आचार्य पतंजलि, पतंजलि स्मरणं करोति। यतो हि सर्वप्रामाणिकः आचार्य पतंजलि यथोत्तरं मुनीनां प्रामाण्यम् इति नियमानुरोधेन। यथोत्तरं मुनीनां प्रामाण्यम् इति नियमात् पतंजलि अस्माकं सर्वप्रामाणिकः आचार्य। फणिपतेन तस्य ग्रहणं भवति, पतंजलेः ग्रहणं। तर्हि फणिस्मरणरूपं मङ्गलं ग्रन्थे लिखति। मनसि मङ्गलाचरणं कर्तुं शक्यते। विघ्नानां नाशो भविष्यति, प्रतिबन्धकस्य नाशो भविष्यति। ग्रन्थे कथं लिखति? ग्रन्थे अवयवरूपेण कथं, अवयवरूपेण ग्रन्थे मङ्गलस्य मङ्गलं कथं लिखति? अवयवरूपं मङ्गलं कथं लिखति? अर्थात् ग्रन्थस्य अवयवरूपं मङ्गलमस्ति। तो ग्रन्थस्य अवयवरूपं मङ्गलं कथं लिखति? निबघननित्यस्य इदमेव तात्पर्यं। तो निबघनम् अर्थात् अवयवरूपं मङ्गलं लिखति। तर्हि कथं लिखति? तर्हि शिष्यशिक्षायै, अर्थात् अस्माकं ये शिष्याः सन्ति ते अपि तथैव कुर्युः इति धिया। तेपि तथैव, अस्माकं शिष्योपि तथैव कुर्यात् इति शिष्यशिक्षार्थम्। अस्माकं शिष्येण यदि कश्चन ग्रन्थः लिखेत् तर्हि तेनापि मङ्गलं क्रियेत्। तदर्थं शिष्यशिक्षार्थं ग्रन्थे लिखति। तदेव उक्तं शिष्यशिक्षायै निबध्नं चिकीर्षितं प्रतिजानीते। कर्तुम् इष्टं चिकीर्षितं, कर्तुम् इष्टं प्रति प्रतिजानीते, प्रतिज्ञां करोति। दीक्षितः किं फणिस्मरणरूपं मङ्गलं? तदानीं फणिभाषितभाष्याब्धे शब्दकौस्तुभमुद्धृतः तत्र निर्णीत एवार्थः संक्षेपेण यः कथ्यते। फणिना भाषितः इति फणिभाषितः, फणिभाषितः भाष्यम् एव अवधि इति भाष्याब्धि, तस्मात् भाष्याब्धे। तो फणिना भाषितं जत् फणिना भाषितं फणिना भाषितः फणिभाषितः फणिभाषितश्चासौ भाष्याब्धि इति फणिभाषित भाष्याब्धि, तस्मात् फणिभाषित भाष्याब्धे। फणिभाषित भाष्याब्धे इति पंचम्यन्तं पदमस्ति। तर्हि भाष्याब्धि अब्धि शब्दस्य समुद्र अर्थः। तर्हि पतञ्जलिना यद् महाभाष्यं भाषितमस्ति, समुद्ररूपं महाभाष्यं भाषितमस्ति, अतएव आकरग्रन्थः उच्यते। अस्माकम् आकरग्रन्थः कः? अस्माकम् आकरग्रन्थः भाष्यमस्ति। रूपः आकरग्रन्थः वर्तते। तर्हि फणिभाषितभाष्याब्धे शब्दकौस्तुभ उद्धृतः, शब्दकौस्तुभ नामकः ग्रन्थः उद्धृतः। येन प्रकारेण समुद्र मंथनेन बहूनि रत्नानि निष्कासितानि देवैः बहूनि रत्नानि निष्कासितानि समुद्रस्य मंथनेन, तेनैव प्रकारेण भट्टोजिदीक्षितेन भाष्यस्य मंथने, भाष्यरूप समुद्रस्य मंथने पतंजलिना यत् फण अस्ति अस्य इति फणि पतंजलि इत्यर्थः। फणि शब्दस्य अर्थः पतंजलि, यतो हि शेषावतारभूतः पतंजलिः, अतः फणिपदेन पतंजलि ग्रहणं। तत् फणिभाषित भाष्याब्धि, तर्हि भट्टोजिदीक्षितेन तेनैव प्रकारेण येन प्रकारेण देवैः समुद्रमंथनं विधाय, समुद्रमंथनं कृत्वा बहूनि रत्नानि निष्कासितानि, तेनैव प्रकारेण भाष्यस्य मंथनेन भट्टोजिदीक्षितेन सप्तकौस्तुभ नामकः रत्नः निष्कासितः। सप्तकौस्तुभ उद्धृतः। सप्तकौस्तुभ
नामक भाष्याब्धे मंथनेन शब्द कौस्तुभ नामक रत्न निष्कासित। कौस्तुभ शब्द से अर्थ मणि अस्ति, तरी शब्द एव कौस्तुभ शब्द कौस्तुभ शब्द रूप का जो मणि अस्ति स मणि निष्कासित। परिभाषित भाष्याब्धे शब्द कौस्तुभ उद्धृत और तत्र निर्णीत एवार्थ, तत्र निर्णीत एवार्थ अर्थात शब्द कौस्तुभे निर्णीत एव अर्थ, शब्द कौस्तुभे यह अर्थ यश्च सिद्धांत निर्णीत निश्चित। शब्द कौस्तुभे जह सिद्धांत अर्थ, शब्द कौस्तुभे निर्णीत एव अर्थ, अर्थ अर्थात सिद्धांत, सिद्धांतीभूत अर्थ, सिद्धांत रूप अर्थ, वैयाकरण सिद्धांत रूप अर्थ। तो वैयाकरण सिद्धांत रूप ज अर्थ सह शब्द कौस्तुभे प्रतिपादित और तत्व निर्णीत ज अर्थ शब्द निर्णीत ज वैयाकरण सिद्धांत रूप शब्द कौस्तुभे वैयाकरण सिद्धांत निर्णीत वर्तते और ते सिद्धांता यह अस्मिन् शास्त्रे तत्र निर्णीत एवार्थ, तत्र शब्द कौस्तुभे एव निर्णीत, शब्द कौस्तुभे निर्णीत एव अर्थ संक्षेपेण यह कथ्यते, संक्षेपेण यह अस्मिन् ग्रंथे कथ्यते उच्यते प्रतिपाद्यते, संक्षेपेण उच्यते। इदानीं पदकृत्यं तो उद्धृत इत्यत्र उद्धृत इति क्रियापदमस्ति, कर्तृपदं तु अत्र नास्ति। तर्हि कौण्डभट्टः लिखति कि उद्धृत इति क्रियापदं यतो हि कर्म वाच्यं क्रियापदमस्ति, कर्मणि उद्धृत इत्यत्र अक्ता प्रत्ययः कर्मणि अर्थे, अतः उद्धृत इति कर्म वाच्यं पदमस्ति, कर्मणि प्रत्ययः कर्मवाच्यं पदमस्ति, क्रियापदं कर्मणि वर्तते। तर्हि कर्मणि क्रियापदमस्ति, अतः अनुक्तः कर्तुः तया क्रियया कर्मवाचक क्रियया अनुक्त कर्तुः आक्षेपो भविष्यति, अनुक्त कर्ता आगमिष्यति। तर्हि अनुक्तकर्ता कः? तर्हि अस्माभिः भट्टो दीक्षितैः अस्माभिः इति शेषः, तदेव लिखति कौण्डभट्टः कि अस्माभिः इति शेषः। तो उद्धृत इति अत्र अस्माभिः इति शेषः, उद्धृत इति कर्मवाचक क्रियापदं दृष्ट्वा अस्माभिः इति अनुक्तकर्तृपदं शेषः अत्र वक्तव्यः। अत्र उक्तः नास्ति इति भावः, अनुक्तः अस्ति, अनुक्तः शेषः, उक्तः नास्ति इति भावः। शेषः अर्थात् अनुक्तः, उक्तः नास्ति। अत्र आक्षेपः कर्तव्यः अनुपत्या। तर्हि भाष्याब्धे शब्दकौस्तुभ उद्धृत इत्युक्तिस्तु शब्दकौस्तुभोक्तानाम् अर्थानाम् आधुनिकोत्प्रेक्षितत्वनिरासाय। इदानीम् उच्यते कि भाष्याब्धे शब्दकौस्तुभ उद्धृत इति कथम् उक्तम्? अस्मिन् मंगले श्लोके मंगले परिभाषित भाष्याब्धे शब्द कौस्तुभ उद्धृत। तो भाष्याब्धे शब्द कौस्तुभ उद्धृत इति कथम् उक्तम्? तदानीम् उच्यते यदि भाष्याब्धे शब्द कौस्तुभ इति नोच्येत तर्हि शब्द कौस्तुभ केनचित् आधुनिकेन, शब्द कौस्तुभ नामकः ज ग्रन्थः स ग्रन्थः केनचित् आधुनिकेन कृतः वर्तते। केनचित् आधुनिकेन माने अप्रामाणिकेन कृतः वर्तते। आधुनिकेन इत्यर्थ अप्रामाणिकेन कृतः वर्तते। यदि अप्रामाणिकेन आधुनिकेन अप्रामाणिकेन कृतः वर्तते तर्हि पाणिनीय व्याकरणस्य कृते तस्य उपादेयत्वं न भविष्यति। स ग्रन्थः उपादेयो न भविष्यति पाणिनीय व्याकरणे, यतो हि अप्रामाणिकेन केनचित् कृतः वर्तते। तदेव उच्यते कि तादृशः बोधो मा भूत्। अतएव उच्यते कि परिभाषित भाष्याब्धे अर्थात भाष्यम् अस्माकं प्रामाणिकः ग्रन्थः वर्तते। अतः भाष्यस्य आलोडनं विधाय, भाष्यस्य आलोडनं कृत्वा अयं शब्दकौस्तुभः ग्रन्थः
कृतः वर्तते। अत्र यावन्तः सिद्धान्ताः सन्ति ते सिद्धान्ताः भाष्यसम्मताः सन्ति, पतञ्जलि सम्मताः वर्तन्ते। अतः पतञ्जलि सम्मताः सन्ति तर्हि अस्माकं सर्वप्रामाणिक आचार्यः पतञ्जलि तैः अनुमोदितः सिद्धान्तः सप्तकौस्तुभे वर्तते। तर्हि पाणिनीय व्याकरणे तस्य उपादेयत्वं भविष्यति, तस्य प्रामाण्यं भविष्यति। अतः स्वकीय ग्रन्थस्य प्रामाण्यं भवेत्। तस्मिन् ग्रन्थे ये सिद्धान्ताः प्रतिपादिताः सन्ति ते सिद्धान्ताः प्रामाणिकाः स्युः। तदर्थमेव मंगले लिखितं यत् फणिभाषित भाष्याब्दे सप्तकौस्तुभुद्धित इति, भाष्याब्दे सप्तकौस्तुभुद्धित इति लिखितमस्ति। तदेव लिखति कौण्डभट्टः कि सप्तकौस्तुभो भोक्तानाम् अर्थानाम् आधुनिकोत्प्रेक्षितत्व निरासाय, आधुनिकेन उत्प्रेक्षितं नास्ति तस्य निरासं कर्तुं, तस्य नाशं कर्तुं, तत् अपहर्तुम् एव लिखितमस्ति फणिभाषित भाष्याब्दे इति। अन्यथा यदि एवम् उक्तं न स्यात् तर्हि तन्मूलकस्य अस्य ग्रन्थस्यापि आधुनिकोत्प्रेक्षिता सारत्वापत्तौ पाणिनीयानाम् अनुपादेयतापत्ते। अर्थात् तस्य तर्हि तन्मूलकः शब्दकौस्तुभमूलकः अयं वैयाकरणभूषण सारग्रन्थः वर्तते। तर्हि अस्य ग्रन्थस्यापि अप्रामाण्यं स्यात्, तस्य निरासं कर्तुं, तद् अपहर्तुम् एव परिभाषित भाष्याब्दे इति उक्तं वर्तते। इदानीम् उच्यते तत्निर्णीत इति कथं लिखितमस्ति? तत्निर्णीत इत्युक्तिः कथं? तर्हि उच्यते तत्निर्णीत एवार्थः संक्षेपेण अपि कथ्यते। संक्षेपेण अत्र तत्र सप्तकौस्तुभे एव निर्णीत, सप्तकौस्तुभे निर्णीत एव अर्थः, सप्तकौस्तुभे निर्णीत एव जो वैयाकरण सिद्धान्तभूत अर्थः स अत्र संक्षेपेण कथ्यते। अर्थात् तत्निर्णीत इत्यनेन ज्ञायते यत् यदि इतोपि अधिक जिज्ञासवः ये वर्तन्ते तैः शब्दकौस्तुभ नामकः ग्रन्थः द्रष्टव्यः इति प्रतिपादयितुं तत्निर्णीत एवार्थः इति लिखितम् अस्मिन् माङ्गलिके श्लोके। इत्थं किम् आगच्छति? इत्थम् आगच्छति यत् तत्निर्णीत एवार्थः इत्यनेन आगच्छति यत् इतोपि अधिक जिज्ञासुभिः सप्तकौस्तुभ नामकः ग्रन्थः द्रष्टव्यः इति भावः। इदानीम् इदमेव अस्यां कक्षायां पाठयित्वा विरमामि। नमो नमः।